LibreOffice Impress प्रस्तुति प्रलेख निर्माणं मूल प्रारूपणं च इत्यस्मिन् स्पोकेन ट्यूटोरियल मध्ये स्वागतम्। पाठेऽस्मिन् वयं पठामः इम्प्रेस् गवाक्षस्य विभागान्, अवसर्पिणी निवेशनं, तत् प्रतिकृतिकरणं, फॉन्ट प्रारूपणं च। अत्र वयं उबुन्तु लिनक्स 10.4 LibreOffice सम्पुट संस्करणं 334 च उपयुञ्ज्महे। अस्माकं सैम्पल इम्प्रेस् प्रस्तुतिम् उद्घाटयामः, या अस्माभिः पूर्वस्मिन् पाठे निर्मिता अस्ति। पटले किं किम् अस्ति तत् पश्यामः। मध्यभागे वयं वर्कस्पेस पश्यामः, यत् अस्माकं कार्यस्थानम् अस्ति। वर्कस्पेस मध्ये व्यू बटन्स इति उच्यमानानि 5 टैब्स सन्ति। साम्प्रतं नॉर्मल टैब चितमस्ति। आउटलाइन व्यू आउटलाइन प्रारूपे प्रत्येकम् अवसर्पिण्यर्थं चिह्नाङ्कितानि क्रमाङ्कितानि च विषयशीर्षकाणि दर्शयति। नोट्स् व्यू प्रत्येकम् अवसर्पिण्यां टीपाः योक्तुम् अनुमतिं करोति, याः प्रस्तुतिसमये न दृश्यन्ते। हैण्डआउट व्यू अवसर्पिणीनां मुद्रणार्थम् उपकरोति। अत्र अवसर्पिणीनां क्रमाङ्कः चेतुं शक्यः, याः वयं प्रतिपर्णं मुद्रयितुम् इच्छामः। स्लाइड सॉर्टर व्यू अवसर्पिणीनां लघुचित्रं दर्शयति। पुनः नॉर्मल व्यू पिञ्जं नुदामः। पटलस्य वामभागे भवान् स्लाइड्स् फलकं पश्यति। सः प्रस्तुतौ अवसर्पिणीनां लघुचित्राणि समाविशति। दक्षिणे भवान् टास्क्स् फलकं पश्यति, यस्मिन् 5 विभागाः सन्ति। लेआउट्स् सेक्शन मध्ये सम्पुटितपूर्वाः रचनाः सन्ति। वयं ताः साक्षात् उपयोक्तुम् अथवा यथावश्यकं परिवर्तयितुं शक्नुमः। एतत् पाठमालिकायाः प्रगतिगुणम्। एषु प्रत्येकं विभागं वयं सविस्तरं पठामः। अधुना अवसर्पिणी कथं निवेशनीया इति पठामः। स्लाइड्स् फलके द्वितीय अवसर्पिणीं चिनोतु। अधुना वयं इन्सर्ट् स्लाइड च नुदामः। दृश्यते यत् द्वितीय अवसर्पिण्याः अनन्तरं नूतना रिक्ता अवसर्पिणी निविष्टा। अवसर्पिण्यै शीर्षकं दातुं क्लिक टु add टाइटल इति टेक्स्ट बार नुदतु। अधुना शॉर्ट टर्म स्ट्राटेजी टङ्कयतु। लेखनपिटकात् बहिर् नुदतु च। तर्हि इत्थं शीर्षकं दातुं शक्यम्। अवसर्पिण्याः प्रतिकृतिं कर्तुं मार्गद्वयम् अस्ति। प्रथममार्गं पश्यतु। इन्सर्ट् डुप्लिकेट स्लाइड च नुदतु। दृश्यते यत् पूर्वस्मिन् सोपाने अस्माभिः निर्मितायाः अवसर्पिण्याः अनन्तरं नूतना प्रतिकृतिः निविष्टा। अथवा वर्कस्पेस फलके स्लाइड सॉर्टर टैब नुदित्वा स्लाइड सॉर्टर व्यू प्रति गच्छतु। अधुना सप्तमीम् अवसर्पिणीं दक्षिणेन नुदित्वा कॉन्टेक्स्ट मेनूतः कॉपी चित्वा ताम् अनुकरोतु। अन्तिम अवसर्पिण्यां दक्षिणेन नुदतु, पेस्ट नुदतु, आफ्टर चिनोतु, ओके नुदतु च। भवता अधुना प्रस्तुतेः अन्ते अवसर्पिण्याः प्रतिकृतिः निर्मिता अस्ति। अधुना फॉन्ट्स् तथा च तत् प्रारूपणस्य कतिपयमार्गान् पश्यामः। लॉन्ग टर्म गोल नाम्नः अवसर्पिणीं द्विवारं नुदित्वा चिनोतु। बॉडी लेखनपिटकं नुदतु, सर्वं लेख्यं चिनोतु च। अधुना तत् उच्छिनत्तु। अधुना इदं टङ्कयतु। reduce costs, reduce dependence on few vendors, develop customized applications। फॉन्ट शैली, फॉन्ट आकारः च इति अनयोः परिवर्तनं LibreOffice राइटर इति अनेन समम्। लेख्ये एकां पङ्क्तिं चिनोतु। टेक्स्ट फॉर्मेट टूलबार मध्ये अल्बनी स्थाने एरियल ब्लैक इति फॉन्ट शैलीं करोतु। अपि च 32 स्थाने 40 इति फॉन्ट आकारं करोतु। लेखनपिटकात् बहिर् कुत्रापि नुदतु। लक्षयतु यत् फॉन्ट परिवर्तितम्। मुख्य मेनु मध्ये फॉर्मेट तथा च कैरेक्टर पर्यायो नुदित्वा अपि वयं फॉन्ट परिवर्तयितुं शक्नुमः। अनेन संवादपिटकः उद्घटेत्, यस्मिन् वयं फॉन्ट शैलीम् आकारं च यथावश्यकं विन्यासयितुं शक्नुमः। एतं संवादपिटकं पिदधामः। फॉन्ट वर्णं परिवर्तयितुं वयं डेवलपमेंट अप टु प्रेजेंट नाम्नः अवसर्पिणीं चिनुमः। बॉडी टेक्स्ट बॉक्स नुदतु, सर्वं लेख्यं चिनोतु च। फॉन्ट कलर चित्रकस्य पार्श्वस्थम् अधोगमं बाणं नुदतु, इष्टं वर्णं चिनोतु च। लेखनपिटकात् बहिर् कुत्रापि नुदतु। वर्णे परिवर्तनं लक्षयतु। बोल्ड, इटालिक्स, अंडरलाइन च इति प्रारूपणं LibreOffice राइटर प्रलेखेन समम्। रिकमेण्डेशन्स् नाम्नः अवसर्पिणीं चिनोतु। बॉडी लेखनपिटकं नुदतु। एकां पङ्क्तिं चिनोतु च।
अधुना बोल्ड इटालिक्स अंडरलाइन चेति चित्रकेषु नुदतु। लेखनपिटकात् बहिर् कुत्रापि नुदतु। लेख्ये परिवर्तनं लक्षयतु। अत्र असौ पाठः समाप्यते। पाठ्यस्मिन् अस्माभिः पठितं संक्षेपेण इम्प्रेस् गवाक्षस्य विभागाः, अवसर्पिणी निवेशनं, तत् प्रतिकृतिकरणं, फॉन्ट प्रारूपणं च। व्यापकपरीक्षा। नूतनां प्रस्तुतिं निर्मातु। तृतीय चतुर्थ्योः अवसर्पिण्योः मध्ये एकाम् अवसर्पिणीं निवेशयतु। प्रस्तुतेः अन्ते चतुर्थ अवसर्पिण्याः प्रतिकृतिं निर्मातु। द्वितीय अवसर्पिण्यां लेखनपिटकं निर्मातु। तस्मिन् किमपि लिखतु। लेख्यस्य प्रारूपणं 32 फॉन्ट आकारे परिवर्तयतु। लेख्यं बोल्ड इटालिक अंडरलाइन नीलं च करोतु। अधस्तनसन्धाने उपलब्धं चलच्चित्रं पश्यतु। इदं स्पोकेन ट्यूटोरियल प्रकल्पं संक्षेपयति। यदि भवत्सविधे उत्तमं बैंडविड्थ नास्ति तर्हि अवारोप्य तद् द्रष्टुं शक्यम्। स्पोकेन ट्यूटोरियल प्रकल्पगणः स्पोकेन ट्यूटोरियल्स् उपयुज्य कार्यशालाः आयोजयति। ऑनलाइन परीक्षाम् उत्तीर्णेभ्यः प्रमाणपत्रम् अपि ददाति। कृपया अधिकज्ञानार्थं contact@spoken-tutorial.org सम्पर्कं करोतु। स्पोकेन ट्यूटोरियल प्रकल्पः टॉक टू अ टीचर प्रकल्पभागः। असौ नेशनल मिशन ऑन एजुकेशन थ्रू ICT MHRD भारतसर्वकारेण साहाय्यीकृतः। अस्य अधिकज्ञानं spoken-tutorial.org/nmeict-intro इत्यत्र उपलभ्यते। एतत् पाठार्थं घाग नन्दिन्या योगदानं कृतम्। सम्पर्कार्थं धन्यवादाः।